तर्हि के शब्दाः तत्र भवन्ति उगवादिगणे गवादिगणे गो हविस् अक्षर विप बर्गिस् अष्टका स्कदा युग मेधा स्नुच्च नाभि नभं च इति गणसूत्रमपि अस्ति तत्र नाभि नभं च शुन संप्रसारणं वा च इति अस्ति दीर्घत्वं तस्य नियोगेन ऊधसो अनङि च केचन कानिचन गणसूत्राणि अपि तस्य अन्तः सन्ति कूप खद धर त्यर असुर अध्वन् क्षर वेद बीज दास इति गवादिगणः एतेभ्यः किं भवति यत् प्रत्ययः भवति तत्र पश्यामः वयं कस्मिन् अर्थे भवति इति तत्र प्राकृतात् इति तत्र अनुवर्तते उगवादिभ्यः यत् तत्र एवमस्ति किं के शब्दाः तत्र दत्ताः सन्ति इति वयं पश्यामः प्राकृतादिरित्येव उवर्णान्तात् गवादिभ्यश्च यत् स्यात् छस्य अपवादः अत्र छ प्रत्ययस्य अपवादः एषः कारणं अधिकारे अस्ति खलु एषः छ अधिकारे अस्ति इति कृत्वा तस्य अपवादरूपेण अत्र यत् प्रत्ययः भवति उवर्णान्तात् गवादिभ्यश्च तत्र गणसूत्रत्रयं तत्र अस्ति तदपि पश्यामः तर्हि तत्र छ प्रत्ययस्य अपवादः एषः तत्र एकैकं पश्यामः तस्य हितार्थम् इति अस्ति तत्र नाभि नभं च इति गणसूत्रम् नाभिशब्दात् हितार्थे यत् प्रत्ययः भवति नाभि इत्यस्य स्थाने नभ आदेशः अपि भवति इत्यर्थः गवादिगणसूत्रं नाभिशब्दः नभादेशं यत् प्रत्ययं च प्राप्नोति इत्यर्थः पश्यतु गवादिगणसूत्रं नाभिशब्दः नभाशब्दं यत् प्रत्ययं च प्राप्नोति इत्यर्थः तत्र एवमस्ति नाभ्यः अक्षः इति नाभ्यक्षः रथनाभावेव इदं नाभीति अत्र कः अर्थः नाभिशब्दादि यत् प्रत्ययः भवति नाभि इति शब्दस्य नभ आदेशः अपि भवति नभ्यः इति रूपं भवति अक्षः नभ्यः इति नाम अक्षः यत्र चक्रं भवति खलु यदा चक्रमिति तस्य मध्ये यः भागः भवति तद् वस्तुतः सः भागः अस्ति नभ्यः इति रथ नभ्यमञ्जनं रथनाभौ एव इदम् इति उक्तम् तत्र रथस्य चक्रं तस्य रथस्य मध्ये यः छिद्रं भवति तद् किमर्थम् इत्युक्ते तद् दण्डं स्थापयितुं तत् छिद्रं भवति खलु तत्र यदा चक्रद्वयं भवति चेत् एकैकचक्रस्य नाभि भवति तत्र यद् छिद्रं भवति तत्र वस्तुतः स दण्डः स्थापयति एक्सिल् इति यदुच्यते तद् तर्हि तस्य तदस्ति नभ्यः नाभये हितः इत्यर्थे नभ्यः इति शब्दः तद् एतस्य प्रयोगः केवलं रथनाभौ एव अस्ति यदा अन्य अस्माकमपि नाभि इति अस्ति तस्य कृते सः नाभिशब्दः अत्र विवक्षितः नास्ति अत्र रथनाभि इति तदेव रथनाभावेव इदम् इति तत्र उक्तमस्ति रथनाभावेव इदम् अनन्तरं तत्र यः मध्यभागे तत्र यदा ग्रीसिंग् इत्यादिकं करोति यत्र तस्य सम्यक् तस्य भ्रमणं भवतु इति कृत्वा तत्र ग्रीस् इत्यादिकम् अथवा तैलं वा यत्किमपि स्थापयति
तद् भवति नभ्यम् इति नपुंसकलिङ्गे नभ्यम् अञ्जनम् इति उक्तं नभ्यम् अञ्जनम् इति नभ्यम् अञ्जनम् नभ्यम् अञ्जनम् तर्हि एवं प्रथमगणसूत्रं तत्र समाप्तं प्रथमगणसूत्रमेव अस्ति नाभिनभं च तर्हि तस्मै हितम् इत्यर्थे अस्ति अयं नियमः अत्र तस्मै हितम् इति अर्थे अयं प्रयोगः अस्तु अनन्तरं पुनः अग्रे गच्छामः अग्रे किमस्ति एकनिमेषः शुनः सम्प्रसारणं वाच दीर्घत्वम् इति गणसूत्रं शुनः सम्प्रसारणं वा च दीर्घत्वम् इति शून्यम् इति प्रयोगः अर्थात श्वन इति शब्दः श्वन शब्दात् तस्मै हितम् इत्यर्थे किं किं भवति यत् प्रत्ययः भवति श्वन इति शब्द तत्र वकारस्य सम्प्रसारणं भूत्वा उकारः भवति तत्र किमस्ति शुनः सम्प्रसारणं वाच दीर्घत्वम् इति अस्ति तत्र किमस्ति पश्यतु अत्र दत्तं स्यात् गवादिगणसूत्रं श्वन शब्दात् यत् स्यात् प्रकृतेः सम्प्रसारणं तर्हि श्व इति तस्य सम्प्रसारणस्य पाक्षिकं दीर्घत्वम् इत्यर्थः तत्र पाक्षिकं श्व इति किं भवति वकारस्य उकारः भवति यदि तत्र शू इति दीर्घः अपि भवितुम् अर्हति पूर्वरूप एकादेशः अपि भवितुम् अर्हति सम्प्रसारणाच्च पाक्षिकमस्ति तत् सम्प्रसारणस्य पाक्षिकं दीर्घत्वं तेन शू इत्यपि रूपं दीर्घपक्षः अपि अस्ति शु इति ह्रस्वपक्षः अपि अस्ति भवन्तः जानन्ति खलु तत्र यदा सम्प्रसारणं भवति चेत् सम्प्रसारणाच्च इति सूत्रेण पूर्वरूप एकादेशः भवति तत् पूर्वरूप एकादेशः अत्र किञ्चित् विकल्पितमस्ति तेन कारणेन अत्र दीर्घ एकादेशः अपि भवति पूर्वरूप एकादेशः अपि भवति तेन शून्यम् इति दीर्घे पूर्वरूप एकादेशे शून्यम् इति अर्थात् ह्रस्वे दीर्घे च अस्माकं बहूनां कृते एतद्द्वयं समानम् अस्ति ह्रस्वदीर्घभेदः एव नास्ति अत्र बहुशः प्रयोगे अस्तु शुने हितम् इत्यर्थे शून्यम् शुने हृतम् इत्यर्थे शून्यम् इति तदा एवमस्ति शुने हितम् इत्यर्थः शुने हितम् इत्यर्थे श्वन इति शब्दः श्वन इति शब्दः श्वन शब्दे वकारः तस्य अनेन गणसूत्रेण सम्प्रसारणं तर्हि शु इति भवति श उ आ तत्र काचित् समस्या अस्ति खलु श्वन या श उ अन या सत्यं श उ अन या सम्प्रसारणं भवति अस्तु सम्प्रसारणं भवति शून या अभवत् शून पूर्वरूप एकादेशः नहीं कथं भवति भो शु श्वन इति भवति प्रक्रिया कथं भवेत्
श्वा श्वन श्वन इति मूलरूपमस्ति खलु श्वा यत् वकारस्य स्थाने उकारः तर्हि किं भवति श उ अन् सम्प्रसारणम् अभवत् श श उ अन् पूर्वरूप एकादेशः भवति तर्हि शुन् भवति उकारस्य तत्र दीर्घः भवति तदेव अहं इदानीं सूत्रं न स्मरामि तत्र किञ्चित् पाक्षिकं दीर्घत्वमस्ति सम्प्रसारणस्य तत्र श्वनाद्य प्रकृते सम्प्रसारणं तस्य सम्प्रसारणस्य पाक्षिकं दीर्घत्वम् इत्यर्थः तं सूत्रम् इदानीं न स्मरामि यदा यदा स्मरणं भवति तदा सूचयिष्यामि इदानीं बुद्धौ न भवति तत्र अन्य प्रक्रिया स्पष्टा अस्ति श व इत्यस्य स्थाने उ अन् त्रिषु अन् अभवत् सम्प्रसारणाच्च इति सूत्रेण पूर्वरूप एकादेशः शुन् भवति तत्र स्पष्टता अस्ति तत्र पाक्षिकं दीर्घमस्ति तस्य सूत्रम् अहं पश्यामि इदानीं तु अहं न स्मरामि तत् सूत्रम् अस्तु अग्रे गच्छामः तर्हि शून्यम् इति द्विधा द्विरूपद्वयं भवति अस्तु अच्छा गणसूत्रेणैव निश्चितमस्ति भवतः दीर्घत्वम् अस्तु गणसूत्रेणैव अस्ति तद् दीर्घत्वं गणेनैव अस्ति आं तदेव अन्य सूत्रं तु न स्मरामि तत्र गणसूत्रे एव अस्ति तद् गणसूत्रस्य अर्थं पश्यतु शुनशब्दस्य प्रकृतेः सम्प्रसारणं तस्य सम्प्रसारणस्य पाक्षिकं दीर्घत्वं तदेव अस्ति सत्यम् अहं तन्न दक्षितवान् अहम् अपरं सूत्रं स्यात् इति किमस्ति भवती म्यूट् अस्ति भवती अन्म्यूट् कृत्वा वदतु यत्किमपि वदति चेत् श्वन शब्दात् यत् स्यात् प्रकृतेः सम्प्रसारणम् अभवत् तस्य सम्प्रसारणस्य पाक्षिकं दीर्घत्वम् इति तर्हि उकारस्य तत्र पाक्षिकं दीर्घत्वं भवति अस्तु रैट् तर्हि शून्यम् इत्यपि भवति शून्यम् इत्यपि योग्यम् ऊधसे अनङ्गच इति अग्रिमं सूत्रम् ऊधशब्दात् यत् स्यात् प्रकृतेः अनङ्गादेशः च इत्यर्थः ऊधस् इति शब्दः ऊधस् इति शब्दात् किं भवति ऊधस् इति भिन्न अर्थे ऊधशब्दस्य प्रयोगः भवति यदा धेनोः यत्र दोहनभागः स्तनभागः सः ऊधस् इत्युच्यते कूपः इत्यर्थे ऊधस् इति शब्दः अस्ति तर्हि भिन्न अर्थे ऊधस् शब्दस्य प्रयोगः भवति तर्हि तत्र ऊधस् इति अत्र कूपः इत्यर्थे स्यात् ऊधसे हितम् एनिवे अर्थः कूपी वा ऊधसे हितम् इत्यर्थे अनङ्गादेशः अपि भवति इति उक्तम् ऊधस् शब्दात् यत् स्यात् प्रकृतेः अनङ्गादेशः च इत्यर्थः ङित् अस्ति चेत् ङित् अनेकाल्लपि अन्त्यस्यैव स्यात् इति तेन किं भवति नकारः इत्यस्ति नकारात् अकारः उच्चारणार्थः ङित्वात् अन्तादेशः तर्हि किं भवति ऊधस् या अनङ्गादेशः तर्हि तत्र सकारस्य स्थाने भवति अन्तिम ऊध अन या ऊध अन या इति भवति ऊध अन या इति भवति तत्र ऊध अन या इति स्थिते किं भवति तत्र ऊध अन पररूपं भवति
पररूपं भवति ऊध अन् ऊधन् इति पररूपमेकादेशः भवति तदनन्तरं पुनः वस्तुतः ऊधन् इति अस्ति चेत् टिलोपः भवितुमर्हति परन्तु तत्र किं भवति एचाभावकर्मणोः इति प्रकृतिभावः तत्र ऊधन् इत्येव तिष्ठति ऊधन् या ऊधन्य इति भवति ऊधन या ऊधन्य इति रूपं भवति ऊधन्यः इति तत्र एवं तावदेव तत्र गणसूत्रत्रयम् अस्ति तस्मिन् गणे वयम् अग्रिमं सूत्रमपि कुर्मः कम्बलाच्च संज्ञायाम् इति अग्रिमं सूत्रं कम्बलात् च कम्बलशब्दात् यत् स्यात् प्राक्रीतीयेषु अर्थेषु संज्ञायाम् इत्यर्थः प्राक्रीतीयेषु अर्थेषु तत्र कम्बलात् च संज्ञायां यत् इति अनुवर्तते कम्बलशब्दात् प्राक्रीतीय अर्थेषु तथा संज्ञाभेदे यत्र तत्र हितम् इत्यादि भिन्न भिन्न अर्थाः भवन्ति तदेव प्राक्रीतीय अर्थाः इति तत्र वयं पश्यामः तत्र संज्ञार्थे नाम इत्यर्थे किं भवति कम्बलशब्दात् यत् स्यात् प्राक्रीतीयेषु अर्थेषु संज्ञायाम् इत्यर्थः मनोरमायाम् अर्थः दत्तः अस्ति कम्बलशब्दः कम्बलशब्दात् यत् स्यात् प्राक्रीतीयेषु अर्थेषु संज्ञायाम् इत्यर्थः तत्र किमस्ति तत्र एतस्य आशयः एवमस्ति कम्बल्यम् इति ऊन् अस्ति खलु ऊन् कम्बल्यम् इत्युक्ते यदा वयं कम्बलनिर्माणार्थं यद् यद् रज्जुनस्ति सूत्रं तस्य कृते यत् उपयुज्यते तद् तावदस्ति तत्र तदेव तत्र किमस्ति ऊर्णापलशतम् इति वदति ऊर्ण इत्युच्यते तत्र संस्कृते तु ऊर्ण हिन्दी भाषायां भवन्तः ऊन् इति वदन्ति कम्बल उपयोगी ऊर्णः तदेव ऊर्णापलशतम् तत् फलशतम् इति तस्य एक माप् अस्ति तत् परिमाणः कम्बल्यम् इत्युक्ते ऊर्णापलशतम् इत्यर्थः अर्थात् फलशतम् ऊर्णापलशतम् इति तत्र किमस्ति परिमाणविशेषसूचकम् ऊनं तावदेव किं वदामः कम्बलनिर्माणाय यदा आवश्यकं तदेव वस्तुतः ऊर्णापलशतम् इति संज्ञा अस्ति तत् कम्बल्यम् इति ऊर्णापलशतम् इत्यर्थः कम्बलाय हितम् इत्यर्थः कम्बलाय हितम् इत्यर्थे कम्बलशब्दात् यत् प्रत्ययः भवति तद् एक संज्ञा अस्ति काम्बल्यम् इति कस्य अर्थः अस्ति ऊर्णापलशतम् अर्थात् एक माप् अस्ति तत् यदा ऊन् एक कम्बलनिर्माणार्थं यावद् ऊर्णः अपेक्षितः तस्य एक परिमाणवाचकः शब्दः सः ऊर्णापलशतम् इति तर्हि कम्बल इति कम्बल्य इति वदति कम्बल्यम् कम्बलशब्दात् यत् प्रत्ययः अकारलोपः कम्बल यत् कम्बल्य इति शब्दः भवति अत्र इतोपि अग्रे तत्र संज्ञायाम् इति अस्ति तत्र केवलं हिता इत्यर्थे चेत् कम्बलीया इति शब्दः भवति अत्र किमस्ति यत् प्रत्ययः संज्ञार्थे भवति अन्यथा केवलं कम्बलाय हितम् इत्यर्थे चेत् छ प्रत्ययः भवति छ प्रत्ययः भूत्वा छ प्रत्ययस्य इयादेशः भवति तत्र किं भवति तत्र कम्बलीया इति शब्दः भवति छ प्रत्ययः भवति छ प्रत्ययस्य इयादेशः तर्हि तत्र कम्बल ईय कम्बलीय इति शब्दः भवति इत्युक्ते तत्र केवलं तस्य सामान्यः अर्थः कम्बलाय हितम् इत्यर्थः तत्र संज्ञा नास्ति संज्ञार्थः तत्र नास्ति इति एवं तावत् उक्त्वा वयम् अत्र तिष्ठामः इदानीं क्षयद् इति प्रकरणम्